सरस्वती नमस्तुभ्यं वरदे कामरूपिणे विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा वसते लक्ष्मी करमध्ये सरस्वती कर्णूले गोविन्दा प्रभाते करदर्शनम् ॐ द्यो शान्तिः अंतरिक्ष शान्तिः पृथ्वी शान्ति आपः शान्ति रोषधयः शान्ति वनस्पतयः शान्ति विश्वे देवा शान्ति अर्पणं ब्रह्महवि ब्रह्माग्नो ब्रह्मणाहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिना ॐ सहनावतु रापः शान्ति रोषधयः शान्ति वनस्पतयः शान्ति विश्वे देवा शान्ति ब्रह्म शान्तस्य कृते जीवन संस्कृतस्य कृते यजन आत्मानम् आहुतं मन्ये वन्दे संस्कृतमातरं पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरं सततं स्मरणीयम् वचसा सततं वदनीयं लोकहितं मम करणीयं लोकहितं मम करणीयं न भोगभवने रमणीयं न च सुखशयने शयनीयं